छन्दश्शाखि शिखान्वितैर्द्विजवरैः संसेविते शाश्वते सौख्यापादिनि खेदभेदिनि सुधासारैः फलैर्दीपिते चेतः पक्षिशिखामणे त्यज वृथा सञ्चारमन्यैरलम् नित्यं शङ्कर पादपद्मयुगली नीडे विहारं कुरु छन्दश्शाखि शिखान्वितैर्द्विजवरैः संसेविते शाश्वते सौख्यापादिनि खेदभेदिनि सुधासारैः फलैर्दीपिते चेतः पक्षिशिखामणे त्यज वृथा सञ्चारमन्यैरलम् नित्यं शङ्कर पादपद्मयुगली नीडे विहारं कुरु छन्दश्शाखि शिखान्वितैर्द्विजवरैः संसेविते शाश्वते सौख्यापादिनि खेदभेदिनि सुधासारैः फलैर्दीपिते चेतः पक्षिशिखामणे त्यज वृथा सञ्चारमन्यैरलम् नित्यं शङ्कर पादपद्मयुगली नीडे विहारं कुरु छन्दश्शाखि शिखान्वितैर्द्विजवरैः संसेविते शाश्वते सौख्यापादिनि खेदभेदिनि सुधासारैः फलैर्दीपिते चेतः पक्षिशिखामणे त्यज वृथा सञ्चारमन्यैरलम् नित्यं शङ्कर पादपद्मयुगली नीडे विहारं कुरु छन्दश्शाखि शिखान्वितैर्द्विजवरैः संसेविते शाश्वते सौख्यापादिनि खेदभेदिनि सुधासारैः फलैर्दीपिते चेतः पक्षिशिखामणे त्यज वृथा सञ्चारमन्यैरलम् नित्यं शङ्कर पादपद्मयुगली नीडे विहारं कुरु छन्दश्शाखि शिखान्वितैर्द्विजवरैः संसेविते शाश्वते सौख्यापादिनि खेदभेदिनि सुधासारैः फलैर्दीपिते चेतः पक्षिशिखामणे त्यज वृथा सञ्चारमन्यैरलम् नित्यं शङ्कर पादपद्मयुगली
पादपद्मयुगली नीडे विहारं कुरु। छन्दश्शाखि शिखान्वितैर्द्विजवरैः संसेविते शाश्वते सौख्यापादिनि खेदभेदिनि सुधासारैः फलैर्दीपिते चेतः पक्षिशिखामणे त्यज वृथा सञ्चारमन्यैरलम् नित्यं शङ्कर पादपद्मयुगली नीडे विहारं कुरु। छन्दश्शाखि शिखान्वितैर्द्विजवरैः संसेविते शाश्वते सौख्यापादिनि खेदभेदिनि सुधासारैः फलैर्दीपिते चेतः पक्षिशिखामणे त्यज वृथा सञ्चारमन्यैरलम् नित्यं शङ्कर पादपद्मयुगली नीडे विहारं कुरु। छन्दश्शाखि शिखान्वितैर्द्विजवरैः संसेविते शाश्वते सौख्यापादिनि खेदभेदिनि सुधासारैः फलैर्दीपिते चेतः पक्षिशिखामणे त्यज वृथा सञ्चारमन्यैरलम् नित्यं शङ्कर पादपद्मयुगली नीडे विहारं कुरु। छन्दश्शाखि शिखान्वितैर्द्विजवरैः संसेविते शाश्वते सौख्यापादिनि खेदभेदिनि सुधासारैः फलैर्दीपिते चेतः पक्षिशिखामणे त्यज वृथा सञ्चारमन्यैरलम् नित्यं शङ्कर पादपद्मयुगली नीडे विहारं कुरु। छन्दश्शाखि शिखान्वितैर्द्विजवरैः संसेविते शाश्वते सौख्यापादिनि खेदभेदिनि सुधासारैः फलैर्दीपिते चेतः पक्षिशिखामणे त्यज वृथा सञ्चारमन्यैरलम् नित्यं शङ्कर पादपद्मयुगली नीडे विहारं